अस्य श्री सुब्रह्मण्य षोडश नाम स्तोत्र महामंत्रस्य अगस्त्यो भगवान ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्ट सिद्ध्यर्थे जपे विनियोगः ध्यानम् षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्रांबरालंकृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनश्चक्रकं पाशं कुक्कुटमंकुशं च वरदं हस्त्यैर्दधानं सदा ध्याये दीप्सित सिद्धिदं शिवसुतं स्कंदं सुराराधितं प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कंद एव च अग्निगर्भस्तृतीयस्तु बाहुलेयश्चतुर्थकः गांगेयः पञ्चमः प्रोक्तः षष्ठ श्रवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्ताः तारकारिस्मृतोदश एकादशश्च सेनानि गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चदारी पञ्चदशः षोडशः शिखिवाहनः षोडशैतानि नामानि यो जपेद् भक्तिसंयुतः बृहस्पति समो बुद्ध्या तेजस्या ब्रह्मणः समः कन्यार्थी लभते कन्या ज्ञानार्थी ज्ञानमाप्नुयात् विद्यार्थी लभते विद्यां धनमश्नुते यद्यत् प्रार्थयते मर्त्यः तत्सर्वं लभते ध्रुवम् श्री सुब्रह्मण्य षोडश नाम स्तोत्रं समाप्तः। अस्य श्री सुब्रह्मण्य षोडश नाम स्तोत्र महामंत्रस्य अगस्त्यो भगवान ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्ट सिद्ध्यर्थे।